ततः पूजाधिकाराय ततः पूजाधिकाराय ततः पूजाधिकाराय भक्तः सत्सङ्गमाश्रितः भक्तः सत्सङ्गमाश्रितः भक्तः सत्सङ्गमाश्रितः कुर्यादात्मविचारं च कुर्यादात्मविचारं च कुर्यादात्मविचारं च प्रतापं चिन्तयन् हरेः प्रतापं चिन्तयन् हरेः प्रतापं चिन्तयन् हरेः ततः पूजाधिकाराय भक्तः सत्सङ्गमाश्रितः कुर्यादात्मविचारं च प्रतापं चिन्तयन् हरेः ततः पूजाधिकाराय भक्तः सत्सङ्गमाश्रितः कुर्यादात्मविचारं च प्रतापं चिन्तयन् हरेः ततः पूजाधिकाराय भक्तः सत्सङ्गमाश्रितः कुर्यादात्मविचारं च प्रतापं चिन्तयन् हरेः।